नमस्कार मित्राणि शुभसन्ध्या। तो अद्य वयं पश्यामः 2019 तम वर्षस्य यद् संस्कृतप्रश्नपत्रमासीत् तस्य प्रश्नपत्रस्य एव ये प्रश्नाः सन्ति तान् प्रश्नान् एकवारं विस्तृतरूपेण चर्चां कुर्मः एव। ततः पूर्वं ये केऽपि अत्र नवीनाः सन्ति ते तु सब्स्क्रैब् आदिकं कर्तुं शक्नुवन्ति, तेन सह टेलिग्राम् मध्ये प्रविशन्तु। इतः भवन्तः परीक्षायाः प्रश्नाः विगतवर्षस्य ये परीक्षायाः प्रश्नाः आसन् तान् प्रश्नान् अपि प्राप्तुम् अर्हन्ति एव। तर्हि अत्र प्रथमप्रश्नः एव वर्तते, भवन्तः द्रष्टुमपि शक्नुवन्ति। नाम इत्यस्य संस्कृतरूपं किम् अस्ति इति। क्षम्यतां, नाम इत्यस्य इङ्ग्रजीरूपं किम् अस्ति? नामिन्, नामन्, पुनश्च नैमिन्, नैम् अथवा नामिन्। तु भवन्तः अत्र उत्तराणि वक्तुम् अर्हन्ति। अत्र पश्यामः चेत् अत्र सम्यक् उत्तरं किं भवति? नाम इत्यस्य संस्कृतरूपं किम् इत्युक्ते अत्र नाम इत्यस्य संस्कृतरूपं भवति नेम् इति, NAME, नैम् एव अत्र किं भवति? सम्यक् रूपं भवति। तेन सह सामान्यरूपेण अपि ज्ञातव्यं भवति, अन्ये ये विकल्पाः सन्ति तेषामपि उत्तरं किं भवेत् इति। अत्र नामिन् इति यद् शब्दः अस्ति, कदाचित् परीक्षासु प्रश्नः अपि आगच्छति। नामिन् इति शब्दस्य इङ्ग्रजीरूपं अथवा नामिन् इति रूपः कस्यां भाषायाम् अस्ति इत्युक्ते एषः भवति जर्मनी भाषायां। स्मरणे स्थापयन्तु, कदाचित् प्रश्नः आगमिष्यति नाम इत्यस्य जर्मनी रूपं किम् इति। जर्मनी रूपं भवति NAMEN इति। तथैव नामिन् इति अस्ति, एतस्य किं भवति? न, एतद् भवति लाटिन् भाषायां सः अस्ति, लाटिन् भाषया अस्ति। अतः एतत् सर्वं सामान्यरूपेण स्मरणे स्थापयन्तु। यथा अन्य एकः विकल्पः अस्ति एव, प्रथमविकल्पः नामन् इति यद् अस्ति, एतद् भवति किम्? अस्माकं वास्तविकरूपेण रोमन् स्क्रिप्ट् द्वारा लिखितम् अस्ति नाम इति। अग्रे गच्छामः इत्युक्ते अत्र N इति न भवति चेत् एतत् किं भवति? रोमन् स्क्रिप्ट् मध्ये अस्ति इति वक्तुं शक्यते एव। परवर्ती अस्ति प्रश्नः, अष्टाध्यायी इत्यस्य कः रचयिता? अष्टाध्यायीग्रन्थं तु वयं जानीमः। अष्टाध्यायी इत्यस्य रचनाकारः कः अस्ति? नागेशभट्टः, भट्टोजिदीक्षितः, रामचन्द्रः अथवा पाणिनिः। तो पश्यामः चेत् अत्र सम्यक् विकल्पः किं भवति? अष्टाध्यायी इत्यस्य रचनाकारः कः अस्ति इत्युक्ते अष्टाध्यायी इत्यस्य रचनाकारः भवति महर्षिपाणिनिः इति। संस्कृतव्याकरणस्य जनकः अस्ति, वयम् एतदपि जानीमः। द्वितीय पुनश्च किं भवति? अष्टाध्यायी यत्र अष्ट अध्यायानां समाहारः भवति, तस्य अपि एषः किं भवति? रचनाकारः भवति। कदाचित् अस्माकं प्रश्नः अपि आगच्छति, मुनित्रयम् इत्युक्ते किम्? अत्र मुनित्रयेषु अपि एतस्य नाम अपि तत्र आगच्छति एव। मुनित्रयं के के इत्युक्ते सूत्रकारः पाणिनि, वार्तिककारः कात्यायनः, पुनश्च भाष्यकारः पतञ्जलि। एते भवन्ति अस्माकं मुनित्रयम् इति। अतः एतदपि किञ्चित् स्मरणे स्थापयन्तु एव। परवर्ती अन्य एकः अपि विकल्पः अस्ति, यथा भवन्तः द्रष्टुमर्हन्ति भट्टोचि इति। कदाचित् मनसि अपि प्रश्नः आगच्छति भट्टोचि दीक्षितः कः इति, अतः परीक्षायामपि आगमिष्यति एव भट्टोचि दीक्षितः किं रचितवान् इति। अतः एतदपि सामान्यरूपेण ज्ञातव्यं भवति एव। अतः सामान्यरूपेण अस्माकं ज्ञातव्यं भवति, संस्कृतव्याकरणस्य कश्चन महान् वैयाकरणज्ञः भवति, यः भवति भट्टोजि दीक्षितः। सप्तदशशताब्द्याः एव तत्र किं भवति? व्याकरणज्ञः आसीत्, यद् भवति तस्य कृतिः भवति सिद्धान्तकौमुदी इति। यतः एतदपि स्मरणे स्थापयन्तु एव। तथैव अन्यपि एकः विकल्पः अस्ति, यद् भवति नागेशः इति। यदपि सामान्यरूपेण ज्ञातव्यं भवति, नागेशभट्टः इति तस्य पूर्णनाम भवति एव। नागेशभट्टः अथवा तद् नागोचिभट्टनाम्ना अपि तद् भवति। यद् अस्माकं नव्यव्याकरणम् इति भवति, तस्य नव्यव्याकरणस्य एषः किं भवति? रचनाकारः भवति। यतः नव्यव्याकरणस्य रचनाकारः कः अस्ति इत्युक्ते नव्यव्याकरणस्य रचनाकारः भवति नागेशभट्टः। भट्टोजिदीक्षितः भवति सिद्धान्तकौमुदी। एतत् स्मरणे स्थापयन्तु, उभयोः एव किं तद् कदाचित् परीक्षायाम् आगमिष्यति एव। परवर्ती प्रश्नः अस्ति, प्रश्नं द्रष्टुं शक्नुमः एव। संस्कृतभाषायाः प्राचीनतमरूपं किम् अस्ति? संस्कृतभाषायाः प्राचीनरूपं किं? गद्यं, सङ्गीतं, छन्दः अथवा सूत्रं? वक्तुं शक्नुमः एव। संस्कृतभाषायाः प्राचीनरूपं किम् अस्ति? संस्कृतभाषा यदि पश्यामः चेत् प्राचीनतमरूपं किं भवति? छन्दः इति। कदाचित् परीक्षासु अपि प्रश्नः अपि आगच्छति, संस्कृतभाषायाः प्राचीनतमं रूपं किं? छन्दः भवति संस्कृतभाषायाः प्राचीनतमरूपम् इति। परवर्ती प्रश्नः अस्ति, कः प्राचीनतमवेदः? प्राचीनतमवेदः कः अस्ति? सामवेद, यजुर्वेद, अथर्ववेद, ऋग्वेद? अत्र वक्तुं शक्यते एव प्राचीनतमवेदः कः अस्ति इति। सामवेद, यजुर्वेद, अथर्ववेद, ऋग्वेद। पश्यामः चेत् अत्र सम्यक् विकल्पः किं भवति? प्राचीनतमवेदः अस्माकं भवति ऋग्वेदः इति। एतत् स्मरणे स्थापयन्तु, अस्माकं प्राचीनतमवेदः भवति ऋग्वेदः इति। वेदस्य विषये अधिकम् अहं चर्चां न करोमि। ऋग्वेदः वास्तविकरूपेण किं भवति? मन्त्रात्मकः भवति। ऋग्वेदः किम् इत्युक्ते मन्त्रात्मकः भवति ऋग्वेदः। यजुर्वेदः भवति गद्यात्मकः इति। कदाचित् प्रश्नः अपि आगच्छति प्रारम्भिकसमये, गद्यस्य दर्शनं कुत्र भवति इति। गद्यस्य दर्शनं अथवा कुतः वयं प्राप्तुं शक्नुमः इत्युक्ते यजुर्वेदात् प्राप्तुं शक्नुमः। तथैव गानमयम् अस्माकं भवति सामवेदः इति। अथर्ववेदः एव औषधीयसम्पर्के अस्ति। अतः कदाचित् वेदत्रयी इति अपि प्रश्नः आगच्छति। अतः एतदपि स्मरणे स्थापनीयं। साम, यजुर् एते सर्वे तत्र आगच्छन्ति एव।
परवर्ती अस्ति वाक्यपदीयं केन विरचितम् इति। व्याकरणक्षेत्रे एतदपि कश्चन महान् पुस्तकम् अस्ति, यथा वयं जानीमः एव सूत्रकारः, वार्तिककारः कः, भाष्यकारः कः, सिद्धान्तकौमुद्या लेखकः कः, तथैव अपरम् एकम् अस्ति वाक्यपदीयम् इति। एतदपि संस्कृतव्याकरणसाहित्ये एव किं भवति, अत्यन्तं महत्त्वपूर्णं स्थानं गृह्णाति एव। वाक्यपदीयस्य रचनाकारः कः इति, पाणिनि, भर्तृहरि, कात्यायन अथवा पतञ्जलि। अत्र तु पूर्वमेव अस्माकं सिद्धं जातं। किम् इत्युक्ते पाणिनिः भवति सूत्रकारः इति। ये केपि संस्कृतव्याकरणे सूत्राणि सन्ति तेषां सर्वेषां सूत्राणां रचनाकारः अथवा सूत्रकारः कः भवति, पाणिनिः भवति। अतः प्रथमविकल्पः न भवितुमर्हति। अनन्तरम् अस्ति किं, पतञ्जलि। पतञ्जलि तु अस्माकं किं भवति, भाष्यकारः भवति। अतः एतदपि असमीचीनविकल्पः भवति। तथैव एतदपि अस्माकं ज्ञानं तु अस्ति एव। किम् इत्युक्ते वार्तिककारः कः इति अपि वयं जानीमः। वार्तिककारः कः इति अपि सर्वेषामपि सामान्यरूपेण किं भवति, ज्ञानं तु अस्ति एव। कदाचित् प्रश्नः अपि आगच्छति, वार्तिककारः इत्युक्ते तस्य अन्यनाम किम् इति अपि कदाचित् प्रश्नः आगच्छति। वररुचि इति अपि तस्य अपरनाम इति, तदपि किञ्चित् स्मरणे स्थापयन्तु। पाणिनिसूत्रकारः, पतञ्जलिभाष्यकारः, कात्यायन अथवा वररुचि किं भवति, वार्तिककारः भवति। तर्हि अवशिष्टः अत्र कः भवति, भर्तृहरिः भवति। अतः अत्र सम्यक् विकल्पः किं जातम् इत्युक्ते भर्तृहरिद्वारा एव किं वाक्यपद्यम् इति ग्रन्थस्य रचना समाप्ता एव। वाक्यपद्यम् इत्यस्य रचना समाप्ता एव। वाक्यपद्यमेव उक्तं किल। अग्रे इतोपि तस्य कृतित्रयं भवति। एतद् किं भवति, त्रयेषु कृतिषु किं के आगच्छन्ति इत्युक्ते शतकत्रयं। कदाचित् प्रश्न एवमपि आगच्छति, शतकत्रयस्य प्रणेता कः इति। अतः शतकत्रयस्य प्रणेता भवति भर्तृहरिः एव। तत्र के शतकत्रयम् इत्युक्ते प्रारम्भिकसमये अस्माकम् आगच्छति शृङ्गारशतकं, वैराग्यशतकं, पुनश्च नीतिशतकम्। एवं प्रकारेण त्रीणि शतकानि तत्र वर्तन्ते एव। अग्रे गच्छामः परवर्ती प्रश्नं प्रति। धातुना प्रत्ययस्य योगेन नूतनं डेस् भवति। धातु इत्युक्ते चिन्तयतु, इदानीं पाठिते एकं धातुः अस्ति, पुनश्च प्रत्ययः एकः अस्ति। प्रत्ययः चिन्तयतु, ल्यूट् प्रत्ययः अस्ति। कृत् प्रत्ययान्त ल्यूट् प्रत्ययः अस्ति एव। इदानीम् एतयोः मेलनेन एकं किं किं निष्पन्नं भवति इत्युक्ते पठनम् इति शब्दस्य निष्पन्नं भवति। एतत्तु वयं जानीमः एव। एतत् पठनम् एतत् किमस्ति, एकः पदः अस्ति। अतः धातुना प्रत्ययस्य योगेन एकं नूतनं किं भवति इत्युक्ते एकं नूतनं पदस्य निर्माणं भवति। अतः सम्यक् उत्तरं किं भवति, पदम् इति भवति। यथा गम् युक्त शत्रु अस्ति चेत् तत्र गच्छन् इति पदस्य निर्माणं भवति। गम् युक्त ति अस्ति इत्युक्ते गति इति पदस्य निष्पन्नं भवति। अतः धातु पुनश्च प्रत्ययः, एतयोः मेलनेन कस्य निष्पन्नः इत्युक्ते सर्वदा स्मरणे स्थापयन्तु, पदस्य निष्पन्नः भवति। बहवः वदन्ति, अहमपि तद् कामेण्ट् अनन्तरं पठामि, तत्र ओडियाभाषया भवतु इति वदन्ति, किन्तु अहं सरलसंस्कृतस्य प्रयोगं करोमि। अतः न कस्यचित् अपि बोधने क्लिष्टं भवति इति चिन्तयामि। परवर्ती प्रश्नं प्रति गच्छामः। कर्णमाध्यमेन ध्वनिग्रहणप्रक्रिया का। कर्णद्वारा यदि भवन्तः ध्वनिग्रहणं कुर्वन्ति तर्हि किं भवति, श्रवणं भवति। यदि नेत्रेण दर्शनप्रक्रिया किम् इत्युक्ते तद् किं दर्शनम् इति भवति, किं नेत्रमाध्यमेन चित्रग्रहणप्रक्रिया का इति कदाचित् प्रश्नः आगच्छति चेत् तद्भवति दर्शनम् इति। स्मरणे स्थापयन्तु, नेत्रमाध्यमेन चित्रग्रहणप्रक्रिया का इत्युक्ते सा भवति दर्शनप्रक्रिया इति। किन्तु कर्णमाध्यमेन ध्वनिग्रहणप्रक्रिया इत्युक्ते श्रवणप्रक्रिया इति। भोजनविषये यदि प्रश्नः आगच्छति चेत् किं भवति एव न, भोजनग्रहणप्रक्रिया तत् भिन्नम् अस्ति एव। इदानीं तत् चिन्तयितुमपि न शक्नुमः। अस्तु एव, इदानीं स्पष्टं जातं। कर्णमाध्यमेन ध्वनिग्रहणप्रक्रिया का इत्युक्ते श्रवणप्रक्रिया। परवर्ती प्रश्नः अस्ति। 1783 ख्रीष्टाब्दे भारतस्य राजधानी का आसीत्। एतत् किञ्चित् नाम संस्कृतस्य महत्त्वम् इत्यादि दर्शयितुमेव एतद् अत्र उल्लिखितः अस्ति। 1783 ख्रीष्टाब्दे भारतस्य राजधानी का आसीत् इत्युक्ते चत्वारविकल्पाः सन्ति, दिल्ली, मुम्बै, चेन्नै, कोल्कत्ता। पश्यामः चेत् अत्र सम्यक् विकल्पः किं भवति, 1783 तमवर्षे एव भारतस्य राजधानी आसीत् कोल्कत्ता इति। एतत् सर्वेषां स्मरणे अस्ति एव। अस्माकं चत्वारः मेट्रो सिटी प्रारम्भिकसमये आसीत् एव, दिल्ली, मुम्बै, चेन्नै, कोल्कत्ता। अग्रे गच्छामः परवर्ती प्रश्नं प्रति। प्रश्नः अत्र वर्तते, भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृति तथा। अहं तु उत्तरमेव उक्तवान् एव। भारतस्य प्रतिष्ठे द्वे डे संस्कृति तथा इति अस्ति। भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृति तथा। कदाचित् प्रश्नः एवमपि आगच्छति, संस्कृतस्य महत्त्वम् इति बोधयितुं प्रश्नः एवमपि बहुवारम् अहं पश्यामि, तत्र भवति किं भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृति तथा इति वाक्यं केन उक्तम् अथवा केन प्रदत्तम् इति प्रश्नः अपि कदाचित् आगच्छति एव। अतः तत्र सम्यक् उत्तरं किं भवति, H.F. विल्सन्। एतत् नाम स्मरणे स्थापयन्तु। H.F. विल्सन् महोदय एव किं कृतवान्, H.S. विल्सन्, क्षम्यताम्, H.S. विल्सन् महोदय एव
एतद् वाक्यम् उक्तवान् एव, भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृति तथा इति। परवर्ती प्रश्नं प्रति गच्छामः। कुमारसम्भवस्य कः कविः? अत्यन्तः सरलः प्रश्नः अस्ति एव, यदि पश्यामः चेत् वयं सर्वेपि एतस्य विषये जानीमः एव। कुमारसम्भवस्य कः कविः? वास्तविकरूपेण कुमारसम्भवस्य कविः भवति कालिदासः, एतत्तु वयं जानीमः एव। कालिदासस्य 7 कृतयः सन्ति, तेषु महाकाव्यद्वयम्, एकम् अस्ति कुमारसम्भवः, अपरम् एकं भवति रघुवंशम् इति। यत् प्रथमं महाकाव्यम् अस्ति इत्युक्ते कुमारसम्भवस्य कदाचित् प्रश्नः आगच्छति सर्गसङ्ख्या का इत्युक्ते तदा सर्गसङ्ख्या भवति 17 इति, एतदपि स्मरणे स्थापयन्तु। कुमारसम्भवस्य केचन प्रमुख अंशाः सन्ति, तान् अपि एकवारं वदामि, तदपि स्मरणे स्थापयन्तु। यथा वयं जानीमः, अत्र एकं प्रसिद्धम् उक्तिः अस्ति, शरीरम् आद्यधर्म खलु साधनम्। ऐषम परीक्षायामपि एषः प्रश्नः आसीत्, कुमारसम्भवे एषा उक्ति कं कस्मै वदति इति, अथवा पार्वतीं कः वदति इति, एवं किञ्चित् प्रश्नः अस्ति एव। तत्र सम्यक् विकल्पः भवति शिवः स्वयमेव तद् ऋषिं रूपं धारयित्वा एव एतद् वाक्यं वदति पार्वत्यै एव। अतः अत्र 17 अङ्काः 17 सर्गाः सन्ति। तदुपरान्त एतद् किं भवति, अत्र शरीरमाद्य धर्म खलु साधनम्, एतद् वाक्यं पार्वत्याः कृते एव शिवः वदति। पुनश्च इतोपि अत्र स्कन्दपुराण, शिवपुराण, रामायणात् एव एतत् किं भवति, उपजीव्यग्रन्थः भवति। सर्गसङ्ख्या 17 भवति। प्रश्नः अपि आगच्छति, किमर्थं कार्तिकेयस्य अथवा कुमारस्य जन्म भवति इत्युक्ते तत्र तारकासुरस्य वधनिमित्तमेव एतस्य जन्म भवति एव। अत्र रस इति पश्यामः चेत् अत्र शृङ्गारसस्य अधिकाधिकप्रयोगः भवति। 17 सर्गेषु यदि प्रसिद्धः सर्गः कश्चन भवति चेत् सः भवति चतुर्थसर्गः। एतत् स्मरणे स्थापयन्तु, प्रसिद्धसर्गः कः इत्युक्ते चतुर्थसर्गः आगच्छति। चतुर्थसर्गे किम् अस्ति, रतिविलापः अस्ति। अत्र किं वर्तते, रतिविलापः भवति। रतिः भवति कामदेवस्य पत्नी भवति रतिः, तस्य कामदेव इत्युक्ते कामदेव कः इत्यपि कदाचित् प्रश्नः भवितुम् अर्हति। कामदेवः भवति मदनः एव, मदनस्य पत्नी भवति रतिदेवी, तस्य विलापविषये एव चतुर्थसर्गे एव वर्णनं भवति एव। एतत्तु सामान्यरूपेण एव तद् ज्ञातवन्तः एव। तद् अनन्तरं भवन्तः इतोपि तद् विस्तृतरूपेण अपि भवन्तः चर्चां कर्तुम् अर्हन्ति, यतोहि तद् किम् अस्माकं कुमारसम्भवस्य विषये एकं स्वतन्त्रं वीडियो अस्ति, तत्रापि गत्वा भवन्तः द्रष्टुम् अर्हन्ति एव। परवर्ती समये इतोपि एकः अस्ति, यथा प्रथमविकल्पः अस्ति माघः। माघः कः इत्युक्ते माघमासः इति न चिन्तयतु, माघः भवति संस्कृतसाहित्यस्य कश्चन कविः एव। माघः किं भवति, माघस्य यद् कृतिः भवति शिशुपालवधम् इति, तदपि अस्माकं पञ्चमहाकाव्यस्य अन्तर्भुक्तं भवति। अत्र सर्गसङ्ख्या भवति 20 इति, एतदपि स्मरणे स्थापयन्तु, सर्गसङ्ख्या भवति 20 इति। परवर्ती समये अस्ति अपर एकः विषयः, अपर एकः कविः अस्ति, यस्य नाम भवति भारवी इति, एतदपि अस्माकं ज्ञातव्यं भवति। अपरः कविः अस्ति कः, भारवी इति। सामान्यरूपेण यदि पश्यामः चेत् भारवी अपि किं भवति, षष्ठशताब्द्याः एव किं भवति, एकः महान् कविः अस्ति, तस्य कृतिः वर्तते किरातार्जुनीयम् इति, एतदपि स्मरणे स्थापयन्तु। तस्य कृतिः का इत्युक्ते किरातार्जुनीयम् इति। किरातरूपधारी शिवः पुनश्च अर्जुनः, एतयोः मध्ये यद् सम्भाषणं युद्धम् आदि भवति तदेव अत्र अस्ति। अत्र रसः कः इत्युक्ते, अत्र रसः भवति वीररसस्य एव अधिकाधिकम् अत्र प्रयोगं दृश्यते एव। बृहत्त्रयीषु अपि अस्माकं किरातार्जुनीयं, शिशुपालवधं, पुनश्च नैषधीयचरितम्, एते सर्वे तत्र समागच्छन्ति एव। तथैव लघुत्रयीषु के इत्युक्ते तत्र कुमारसम्भवः, रघुवंशः, पुनश्च अस्माकं किं वर्तते, मेघदूतम्, एतेषाम् आगमनं भवति एव। अस्तु, परवर्ती समये तु अस्ति एव क्षणमेकं, परवर्ती समये अस्ति श्रीहर्ष। एतस्य विषये अपि सामान्यरूपेण ज्ञातव्यं भवति। श्रीहर्षस्य कृतिविषये तु प्रायः सर्वेषां तु ज्ञानं स्यात् एव, तथापि सामान्यरूपेण जानीमः एव श्रीहर्षस्य विषये। श्रीहर्षः कः, श्रीहर्षः भवति अस्माकं 12 शताब्द्याः एव एषः एकः महान् कविः भवति, प्रसिद्धनाट्यकारः भवति। तस्य प्रसिद्धः कृतिः इत्युक्ते तद्भवति नैषधीयचरितम् इति, बहु अत्र चर्चां कृतवन्तः एव। अस्तु, परवर्ती प्रश्नः अस्ति, कार्पदे संस्कृतेन किं स्यात्? कार् इति यद् एकं पदम् अस्ति, तत् पदं संस्कृतभाषा किं भवति? कार् इति पदस्य संस्कृतं भवति कार् इति, यतोहि कार् एतत् पदं किम् अस्ति, आङ्ग्लपदम् अस्ति, वैदेशिकशब्दः भवति। वैदेशिकशब्दानामेव परिवर्तनं कर्तुं वयं न शक्नुमः एव। यथा एकः शब्दः अस्ति रेलयानम् इति, संस्कृतभाषया अपि रेलयानम् अस्ति, यतोहि रेल् इति किमस्ति, वैदेशिकशब्दः अस्ति। अतः वैदेशिकशब्दानां वयं तु साक्षात् परिवर्तनं कर्तुं न शक्नुमः एव। यथा इदानीं दृश्यते अपि बाष्पचालितयानम् इति वदन्ति, किन्तु बाष्पेन तु इदानीं न चलति, इन्धनचालितयानम् इति वदन्ति, किन्तु इदानीं तु इन्धनेन न चलति। अतः सम्यक् किम् अस्ति, यद् वैदेशिकशब्दाः सन्ति ते वैदेशिकशब्दाः तथैव व्यवहारः करणीयः एव। अस्तु, परवर्ती प्रश्नं प्रति गच्छामः।
भण्डारकरमतेन अनुवादपद्धतिः कतिविधा इति प्रश्नः अत्र वर्तते। भण्डारकरमतानुसारम् अथवा भण्डारकरस्य चिन्तनानुसारम् अनुवादपद्धतिः कतिविधा इति, द्विविधा, त्रिविधा, चतुर्विधा अथवा पञ्चविधा। पश्यामः चेत् तत्र सम्यक् विकल्पः किं भवति, चतुर्विधा इति अस्ति। केचते इति कदाचित् अपि प्रश्नः आगच्छति। प्रारम्भिकसमये किं भवति, भण्डारकर्तृ विषये तु वयं जानीमः एव, कश्चन भारतीयः एव आसीत्, यः इङ्ग्रेजी जनानां कृते संस्कृतस्य पठनाय कश्चन सुजगमेव परिकल्पितवान् एव, स भवति भण्डारकरः इति। डॉक्टर गोपालकृष्ण भण्डारकरः एषः स्वयमपि एकं पुस्तकमपि लिखितवान्। तस्य पुस्तकस्य नाम भवति ए संस्कृत फॉर अप्रोच एवं किमपि अस्ति, पूर्णं नाम किञ्चित् न स्मरामि। पार्ट 1 पार्ट 2 इति पुस्तकद्वयं तद् लिखितवान्। शिवराम आप्टे इति एकः अपि शिक्षावित् आसीत्, सः अपि एतस्य पुस्तकस्य समर्थनं करोति एव। भण्डारकरमतानुसारम् अनुवादपद्धतिः यदि वयं पश्यामः चेत् एषा पद्धतिः चतुर्विधा भवति। प्रारम्भिकसमये किं भवति, व्याकरणपाठः, अभ्यासः, मातृभाषातः आङ्ग्लं प्रति, पुनश्च आङ्ग्लभाषातः मातृभाषां प्रति। इत्युक्ते अत्र मातृभाषा इति शब्दस्य कथनस्य अभिप्रायः किं भवति, संस्कृतम् इति। संस्कृतात् आङ्ग्लभाषाम्, आङ्ग्लभाषातः संस्कृतं प्रति। इत्युक्ते ये वैदेशिकाः आसन् ते अस्माकं भारतीयसंस्कृतिं पठितुम् इष्टवन्तः, किन्तु तेषां सविधे सम्यक् विकल्पः न आसीत्। गुरुकुलेषु ते न गच्छन्तः आसन्। अतः एषः भण्डारकरमहोदयः किं कृतवान्, ये प्रारम्भिकसमये तान् सामान्यं व्याकरणं पाठयतु, अनन्तरम् अभ्यासं कारयतु, अनन्तरं ये केपि अस्माकं शास्त्राणि सन्ति, यानि कानि अपि शास्त्राणि सन्ति, यथा ज्योतिषशास्त्रं भवतु, शिल्पशास्त्रं भवतु, वास्तुशास्त्रं भवतु, तेषां सर्वेषां शास्त्राणां किं कुर्वन् आसीत् इत्युक्ते तत्र अनुवादं सः कृतवान् आङ्ग्लभाषायाम्। अनन्तरं ते पठितवन्तः एव। अतः अत्र सम्यक् रूपेण स्मरतु, चतुर्विधा इति। केचते इत्युक्ते व्याकरणपाठः, अभ्यासः, मातृभाषातः आङ्ग्लं प्रति, आङ्ग्लतः मातृभाषां प्रति। एतत् पुनश्च एतस्य पूर्णनाम भण्डारकरस्य तद्भवति डॉक्टर गोपालकृष्ण भण्डारकर इति। तस्य नाम्ना एव अनुवादपद्धतिः इति भवति अपि। परवर्ती प्रश्नः अस्ति, शास्त्रं श्रुत्वा कण्ठस्थीकरणं प्रणाली। शास्त्रं श्रुत्वा यद् कण्ठस्थीकरणं भवति, सा का प्रणाली इति प्रश्नं करोति एव। शास्त्रं श्रुत्वा कण्ठस्थीकरणं प्रणाली भवति। एतत् किञ्चित् चिन्तयन्तु एव। शास्त्रं श्रुत्वा कुत्र भवति स्म, श्रवणम् इति कार्यम् अस्माकं पारम्परिकपद्धत्याम् आसीत्। इदानीमपि गुरुकुलेषु यदि गच्छन्ति चेत् तत्रापि छात्राः किं कुर्वन्ति, किं सम्पूर्णं मन्त्रः, सम्पूर्णं पुस्तकमपि रटित्वा एव वक्तुम् अनुक्षणं सम्भवन्ति एव। मम महाविद्यालये एकः तेलुगु भाषायाः अध्यापकः अस्ति। एकम् उदाहरणं वदामि स्वजीवनस्य। तस्य एव किं भवति, सः पारम्परिकप्रणाल्याम् एव संस्कृतम् अधीतवान्। वास्तविकरूपेण सः तेलुगु अध्यापकः अस्ति, किन्तु एतावत् तस्य ज्ञानं वर्तते संस्कृतविषये, यतोहि तस्य परिवारः सम्पूर्णः एव संस्कृतः। सः, तस्य भ्राता अस्ति, सः अपि संस्कृतमपि, इत्युक्ते आन्ध्रप्रदेशे कस्मिंश्चित् विश्वविद्यालये संस्कृतविभागे एव अध्यापकः अस्ति। तस्य पिता संस्कृतपण्डितः आसीत्। ततः सः किम् उक्तवान्, प्रातः एव ब्रह्ममुहूर्ते इत्युक्ते 3 उत्थाय पितुः सविधे उपविश्य एव पिता यद् किमपि वदन् आसीत् तस्य मुखं श्रुत्वा वयम् अधीतवन्तः एव। अतः एतत् सर्वं विषयम् अस्माकं मुखे इदानीं कण्ठस्थम् अस्ति इति। इत्युक्ते कदाचित् अहं छात्रान् तु अभिज्ञानशाकुन्तलं पाठयामि, किन्तु श्लोकं कदाचित् अहं विस्मरामि एव। किन्तु यदि श्लोकस्य प्रथमापङ्क्तिम् अहं वदामि चेत् सः अनुक्षणं वदति एव। तादृशविद्वान् कुतः लभ्यते इत्युक्ते पारम्परिकप्रणाल्यां यदि वयं पठामः शास्त्रं, तर्हि बहु इत्युक्ते किं शास्त्रम् अधीतुं वयं शक्नुमः एव। इत्युक्ते कण्ठस्थं तस्मिन् समये प्राधान्यम् आसीत्, किन्तु इदानीं किम् अस्ति इत्युक्ते कण्ठस्थापेक्षया मनोवैज्ञानिकदृष्ट्या भवति, छात्राणां विषयस्य ज्ञानं सम्यक् भवेत् इति चिन्तनमस्ति एव। अस्तु, व्यावहारिकव्याकरणं किम् इति उच्यते। परवर्ती प्रश्नः अस्ति, व्यावहारिकव्याकरणं किम् इति उच्यते। अधिकं न चर्चां कुर्मः तद्विषये। प्रकृतव्याकरणं, छद्मव्याकरणं, पाणिनिव्याकरणम् अथवा सारस्वतव्याकरणं। व्यावहारिकव्याकरणम् अस्माकं वास्तविकरूपेण किम् अस्ति, छद्मव्याकरणम् इति। एतत् स्मरणे स्थापयन्तु, छद्मव्याकरणम् इति भवति एव। कदाचित् प्रश्नः अपि आगच्छति, व्यावहारिकव्याकरणस्य आङ्ग्लनाम किं, तद् आङ्ग्लनाम भवति फङ्क्षनल् ग्रामर् इति। फङ्क्षनल् ग्रामर् इति भवति। परवर्तिसमये तात्विकव्याकरणम्, एतस्य आङ्ग्लरूपं किम् अस्ति, तत् तात्विकव्याकरणं भवति फार्मल् व्याकरणम् इति। अतः एतत् पदद्वयं किञ्चित् भवन्तः स्मरणे स्थापयन्तु एव। अस्तु, परवर्ती प्रश्नं प्रति गच्छामः। संस्कृतशिक्षणार्थं डेस् अध्ययनम् आवश्यकम् अस्ति। संस्कृतं यदि भवन्तः पठितुम् इच्छन्ति, तदर्थम् एतेषु कस्य अध्ययनम् अत्यन्तम् आवश्यकम् अस्ति। तर्हि तत्र प्रमुखं भवति, संस्कृतशिक्षणार्थं व्याकरणस्य अध्ययनम् अत्यन्तम् आवश्यकं भवति। संस्कृतशिक्षणार्थं व्याकरण अध्ययनस्य अत्यन्तम् आवश्यकं भवति। यदि व्याकरणम् अत्र न भवति चेत् तत्र साहित्यं भवति, साहित्यम् इति चेतव्यं। यदि साहित्यस्थाने यदि भाषा इति भवति चेत् भाषा इति तत्र चेतव्यम्। अतः विकल्प अनुगुणमेव सर्वदा ग्रहणीयं भवति एव। यदि यत्रापि एवं भवति, संस्कृतशिक्षणार्थं डेस् अध्ययनम् आवश्यकं, तत्र श्लोकस्य स्थाने भवति संस्कृतभाषाश्रवणस्य, अनन्तरं कथनस्य,
अन्तिमे एकः विकल्पः भवति किं तत्र उच्यते तत् भाषापरिवेशस्य इति। तत्र भाषापरिवेशस्य अत्यन्तम् आवश्यकं भवति एव। अतः एषः विषयः प्रश्नः अन्यः भवति एव। विकल्पान् दृष्ट्वा एव तत् लेखनीयं भवति एव। परवर्ती समये अस्ति प्रश्नः अस्ति व्याकरणं डे स्मृतम् इति। व्याकरणम् इत्युक्ते किं? श्रोतं, चक्षुः, घ्राणम् अथवा मुखं। व्याकरणं नाम किं? पश्यामः चेत् तत्र सम्यक् विकल्पः किं भवति? व्याकरणं नाम मुखम् इति। यद् वेदाङ्गपुरुषः अस्माकं पूर्वमपि अस्ति, तस्य वेदाङ्गपुरुषस्य मुखं किम् इत्युक्ते तद् मुखं भवति व्याकरणम् इति। एतत् सामान्यरूपेण स्मरणीयमेव। अन्ये च विकल्पाः सन्ति यथा चक्षुः भवति ज्योतिषं, तथैव घ्राणं भवति शिक्षा भवति घ्राणं, तदेव इतोपि किं भवति? श्रोतं भवति निरुक्तः, छन्दः भवति पादः, कल्पः भवति हस्तः। एतत् किञ्चित् स्मरणे स्थापयन्तु। श्रोतं निरुक्तः, चक्षु ज्योतिषं, घ्राणं शिक्षा, कल्पः हस्तः, छन्दः पादः। एवं प्रकारेण तद् वेदाङ्गपुरुषस्य षड् अङ्गानि सन्ति एव। परवर्ती प्रश्नः अस्ति एतद् आरोहपद्धतितः एव गृहीतं भवति। जलबिन्दुनिपातेन क्रमशः पूर्यते टेस्। अत्र शून्यस्थानं भवति एव। जलबिन्दु एकमेकं यथा जलबिन्दुपद्धतिना एकः घटः यदि अस्ति चेत् सः घटः पूर्णं भवति। श्लोकं तु वास्तविकरूपेण नीतिमञ्जरी इति नाम्ना यद् पुस्तकं वर्तते, अथवा तद् न स्मरामि पुस्तकस्य, पुस्तकं तु स्मरामि किन्तु तद् पाठस्य नाम न स्मरामि। नीतिश्लोकाः सन्ति नवमश्रेण्याः संस्कृतपुस्तके, तत्र प्रथमश्लोके भवति जलबिन्दुनिपातेन क्रमशः पूर्यते घटः सक्रम सर्वविद्यानां धनस्य च धर्मस्य च। तत्र सम्यक् विकल्पः किं भवति? घटः इति भवति। परवर्ती प्रश्नः अस्ति पश्यन्तु परोक्षपद्धति डेस् भागे गृहीता भवति। या परोक्षपद्धतिः अस्ति सा पद्धतिः कस्मिन् भागे गृहीतं भवति अथवा कस्मिन् भागे गृहीतं भवति? गद्यभागे, पद्यभागे, कथाभागे, चम्पूभागे। पश्यामः चेत् तत्र समीचीनविकल्पः किं भवति? वास्तविकरूपेण परोक्षपद्धतिः अस्माकं पद्यभागे एव गृहीतं भवति। एतत् स्मरणे स्थापयन्तु। कस्मिन् भागे इत्युक्ते पद्यभागे एव गृहीतं भवति, न तु कथा, न तु चम्पू, न तु गद्ये एव। इतोपि परोक्षपद्धतिद्वारा वयं किं पाठयितुं शक्नुमः? पद्यपद्धतिद्वारा परोक्षपद्धतिद्वारा इतोपि वयं अतिरिक्तसाहित्यं, पुनश्च नाटकं तु न वक्तुं शक्नुमः, कथा इत्यादि अपि पाठयितुं वयं शक्नुमः एव। परोक्षपद्धतिविषये अपि सामान्यरूपेण इतोपि किञ्चित् ज्ञातव्यं भवति। वास्तविकरूपेण किं भवति? एषा तु अमनोविज्ञानिपद्धतिः इति भवति। अत्रापि इतोपि किं भवति? उभयकेन्द्रिक श्रेणीगुरुः भवति। यथा अत्र शिक्षकस्य महत्त्वं भवति, छात्रस्य अपि महत्त्वं भवति। तदुपरान्त् ज्ञातात् अज्ञातं प्रति गच्छति। प्रश्नः आसीत् गतवर्षे, ज्ञातात् अज्ञातं प्रति गमनं का पद्धतिः अनुसरति? ज्ञातात् अज्ञातं प्रति गमनम् अस्माकं भवति परोक्षपद्धतिः इति। अत्रापि इतोपि शिक्षकः किं करोति? अनायासेन श्रेणीगृहे पठनकार्यं चालयति एव। एते सर्वे केचन गुणाः भवन्ति परोक्षपद्धत्या एव। परोक्षपद्धतिः अपि कुत्रचित् आगच्छति। परोक्षपद्धतिः अपि कया नाम्ना प्रसिद्धं भवति इति? परोक्षपद्धतिः सूत्रपद्धतिनाम्ना अपि प्रसिद्धं भवति एव। अस्तु, परवर्ती प्रश्नं प्रति गच्छामः। उपस्थापनसोपाने शिक्षकः प्रथमं किं करोति? उपस्थापने यदि सोपानं वयं यदि स्मरामः चेत् उपस्थापनसोपाने शिक्षकस्य प्रथमं कार्यं किं भवति? आदर्शवाचनं, छात्रदर्शनं, कथाश्रवणं, पाठलिखनम् इति। एतस्य उत्तरं यदि भवन्तः पुस्तकं पश्यन्ति, संस्कृतशिक्षणशिक्षादानपद्धतिः, तर्हि पुस्तके उभयत्र भिन्नं भिन्नं मतमस्ति एव। कदाचित् अहं स्मरामि कथम् एतत् पुस्तकम् इत्युक्ते सर्वकारेण गृहीतम्, अत्र संशोधनम् एतस्य पुस्तकस्य न भवति। वारं वारम् एतस्य पुस्तकस्य अपि अनुकरणार्थं छात्रान् निर्दिशति। यथा अत्र अस्माकं गद्यशिक्षणे सोपानत्रयम् इति अस्माकं ज्ञानं तु वर्तते एव। एकः उपक्रमः इति तु प्रथमं भवति, यथा प्रस्तावना इति। तदुपरान्त् आगच्छति उपस्थापना इति, अनन्तरम् आगच्छति प्रस्तुतिः इति। उपक्रमः, उपस्थापना, प्रस्तुतिः इति तत्र सोपानत्रयं वर्तते एव। तत्र यदि प्रारम्भिकसमये इत्युक्ते चतुर्थपञ्चमे पुटे यदा अहं दृष्टवान्, तत्र किम् अस्ति? प्रयोगे इति स्थाने, अथवा तद् प्रयोगे इति स्थाने प्रयोगे इति प्रस्तुति इति स्थाने तत्र उल्लिखितः अस्ति। प्रस्तुतितः प्रयोगे इति स्थाने उल्लिखितः अस्ति आदर्शवाचनम् इति। 7-8 पुटानि इत्युक्ते प्रत्यक्षपद्धतिं यदा अहं गतवान् तत्र अहं दृष्टवान् उपस्थापनसोपाने अस्ति आदर्शवाचनम् इति। अतः पुस्तके सामान्य तु टङ्कणदोषः भवति, तत्र न चिन्तनीयमेव। आदर्शवाचनसोपाने शिक्षकः किं प्रथमं करोति? आदर्शवाचने शिक्षकः प्रारम्भिकसमये, क्षम्यताम्, उपस्थापनसोपाने शिक्षकः प्रारम्भिकसमये आदर्शवाचनं करोति। अतः अन्यत्र न चिन्तनीयम्, अन्यत्र विषये न लेखनीयं, न द्रष्टव्यं, स्मरणे स्थापनीयमेव। उपस्थापनसोपाने शिक्षकस्य प्रथमं कार्यं किं? तद्भवति आदर्शवाचनम् इति। आदर्शवाचनं तस्य अंशः अस्ति एव, न तु प्रथमं कार्यम् इति। परवर्ती प्रश्नः अस्ति एव, आङ्ग्लभाषा एव अत्र लिखितम् अस्ति एव। किं किम् इति अस्ति? प्रयोगः इत्यस्य आङ्ग्लरूपं किम् इति?
प्रयोगः इति यत् सः यः शब्दः भवति तस्य शब्दस्य आङ्ग्लरूपं किम् अस्ति इति अत्र प्रेजेण्टेशन् अप्लिकेशन् कम्परियसन् प्रीपार्टिशन् क्षम्यतां सामान्य उच्चारणदोषः भवति एव तत्र प्रथमे किम् अस्ति प्रथमशब्दस्य उच्चारणं भवति प्रस्तावना अथवा उपक्रमः अनन्तरम् अस्ति प्रेजेण्टेशन् इत्युक्ते प्रस्तुतिः इति भवति एतत् सर्वं स्मरणे स्थापयन्तु एतस्य भवति प्रस्तावना अथवा उपक्रमः इति प्रेजेण्टेशन् इत्युक्ते एतस्य उत्तरं भवति एव प्रेजेण्टेशन् इति प्रस्तुतीकरणम् एतदपि स्मरणे भवेत् एव अप्लिकेशन् इत्युक्ते किं भवति तत्र प्रयोगः इति भवति अत्र सामान्य उपरि अधः अस्ति एव कम्परिसन् इत्युक्ते तुलना इति भवति अतः प्रयोग इत्यस्य शब्दस्य अर्थं किं भवति अप्लिकेशन् इति परवर्ती प्रश्नं प्रति गच्छामः एकमात्रविशिष्टः कालः कस्य अस्ति एकमात्रविशिष्टः कालः कः एकमात्रविशिष्टः कालः ह्रस्व दीर्घ प्लुत अथवा गुरु एकमात्र उच्चारणार्थं यदि समयः आगच्छति चेत् एकमात्र उच्चारणकालः भवति ह्रस्वः इति ह्रस्वस्य एकमात्रकालः दीर्घस्य द्विमात्रकालः दीर्घ प्लुत त्रिमात्रकालः एवं प्रकारेण तत्र प्रसिद्धम् अस्ति एव अग्रे परवर्ती प्रश्नः अस्ति एतत् भाषणकौशलसन्दर्भात् वर्तते एव परा पश्यन्ति वैखरी डेश्च चतुर्विधा वाणी परा पश्यन्ति वैखरा मध्यमा इति वाणेः चतुर्धा रूपं भवति एव परा पश्यन्ति वैखरी मध्यमा इति वाणेः चतुर्धा रूपं भवति एव परवर्ती प्रश्नः अस्ति मारुतस्तु उरसि चरन् मन्दं जनयति किं फलं बलं सुरं पीडां पश्यामः चेत् अत्रापि सम्यक् विकल्पः किं भवति मारुतस्तु उरसि चरन् मन्दं जनयति बलं मारुतस्तु उरसि चरन् मन्दं जनयति बलम् इति रूपम् उत्तरं शुद्धं भवति परवर्ती प्रश्नः अस्ति श्रेणीगृहनिकटे उच्चाङ्गस्वरः पाठश्रवणे सृजति यदि श्रेणीगृहनिकटे यदि उच्चस्वरेण यदि भवन्तः पठन्ति तेन का हानिः भवति का समस्या भवति वेगः बाधा बुद्धिः अथवा आग्रहं श्रेणीगृहनिकटे यदि उच्चस्वरेण पठनं भवति तेन किं भवति बाधां सृजति बाधा सृष्टिः भवति एव अतः उच्चाङ्गस्वरेण न पठनीयः एव शिक्षणप्रणाली द्विविधा एका अस्ति मौखिकप्रणाली अपरा एका का इत्युक्ते एका मौखिक अपरा एका अस्ति लिखनप्रणाली शिक्षणप्रणाली या शिक्षणप्रणाली अस्माकं द्विविधा अस्ति एका प्रणाली अस्ति मौखिक अन्य एका प्रणाली अस्ति लिखनम् इति परवर्ती प्रश्नः अस्ति पाणिनिव्याकरणमतेन संस्कृतभाषायां वर्णसङ्ख्या पाणिनिव्याकरणानुसारं संस्कृतवर्णमालायां वर्णसङ्ख्या का इति सम्यक् विकल्पः अत्र किं भवति अत्र 42 इति वर्णः इति तत्र भवति एव कदाचित् एवमपि प्रश्नः भविष्यति केच ते 24 वर्णाः इति तत्र भवन्तः अपि किं तत्र चेतुमर्हन्ति वक्तुमर्हन्ति तद् 24 के वर्णाः इत्युक्ते प्रारम्भिकसमये हर्षध्वनिः 4 क्षम्यतां क्षणं हर्षवर्ण हर्ष इत्युक्ते अ इ उ रु लृ इत्युक्ते लृ इति प्लुतवर्णः अपि योजनीयमेव 5 ए ऐ ओ उ इति 4 आहत्य भवति 9 स्पर्शवर्णः इत्युक्ते सर्वे क च ट तप इत्युक्ते पञ्चवर्गीयवर्णः संख्या भवति 25 4 अन्तस्थवर्णः 4 उष्णवर्णः आहत्य संख्या भवति 33 आहत्य संख्या किम् अस्ति इदानीं 42 स्मरणे स्थापयन्तु 4 हर्षस्वरः पुनश्च एकः प्लुतवर्णः आहत्य 5 ए ऐ ओ उ 4 9 स्पर्शवर्णानां संख्या अस्ति 25 ये भवन्ति क च ट तप वर्गीयवर्णाः 4 अन्तस्थः इत्युक्ते यरळव एवं 4 उष्णवर्णः इत्युक्ते श श श ह आहत्य संख्या भवति 33 आहत्य संख्या भवति 9 अनन्तरं भवतु पश्यन्तु 42 वर्णाः सन्ति विना शब्दं पठनं किं पठनं शब्दं विना यदि भवन्तः पठन्ति तर्हि तत् पठनं कीदृशं पठनं भवति आक्षरिकपठनं गृहपठनं सस्वरपठनं अथवा मौनपठनं विना शब्देन यदि भवन्तः पठन्ति तर्हि तद् किं पठनं भवति इत्युक्ते तत् मौनपठनं भवति एतत् स्मरणे स्थापयन्तु यतो यत्र शब्दमेव न आगच्छति तद् प्रश्नात् एव स्पष्टं भवति एतत् पठनं कीदृशं पठनम् इत्युक्ते एतत् पठनं भवति अस्माकं मौनपठनम् इति अन्ये ये विकल्पाः सन्ति तान् अपि सामान्यरूपेण ज्ञातव्यं भवति यथा आक्षरिकपठनं नाम किं कदाचित् प्रश्नः आगमिष्यति आक्षरिकपठनं नाम किम् एकम् अक्षरं दृष्ट्वा यत् पठनं भवति तद् भवति आक्षरिकपठनं पठनं यदि प्रश्नः आगतः अथवा पठनकौशलसम्पर्के सामान्यरूपेण अपि ज्ञातव्यं भवति पठनस्य तत्र विभागत्रयं भवति एकमस्ति मुखरता भावग्रहणीयता पुनश्च भवति पठनगतिः इति तद् मुखरता इत्यस्य एव अंशः एव किं भवति सस्वरपठनम् अन्यमेकमस्ति मौनपठनम् इति सस्वरपठनम् इत्युक्ते स्वरेण सह यत् पठ्यते तदेव भवति अस्माकं सस्वरपठनम् इति
सस्वरपठनमपि वास्तविकरूपेण किं भवति, त्रिषु भागेषु विभक्तं भवति। एकमस्ति चतुर्षु भागेषु एकमस्ति लययुक्तपठनं, मौखिकपठनम्, एकमस्ति आक्षरिकपठनं, पुनश्च गृहपठनम्। अक्षरपठनम् इत्युक्ते किम्, ओरल् रीडिङ्ग्, एतत् किञ्चित् वर्ड् वैस् क्षम्यतां, वर्ड् बै वर्ड् रीडिङ्ग् तद् भवति आक्षरिकपठनम्। एकमेकं पदं दृष्ट्वा पठनमेव भवति अस्माकं वर्ड् रीडिङ्ग् इति। तथैव अन्ये ये सन्ति, यथा मौनपठनम् इत्युक्ते किं, मौनपठनं नाम भवति मौनपठनम् इत्युक्ते मौनमेव स्थित्वा पठनमेव, तद् अग्रे अधिकं तु न वक्तुं शक्नुमः एव। पुनश्च गृहपठनं, कदाचित् प्रश्नः, गृहपठनम् इत्युक्ते किं, गृहपठनं नाम होम् रीडिङ्ग् भवति। सस्वरपठनं तु ज्ञातवन्तः एव, सस्वरपठनम् इत्युक्ते सौण्ड् रीडिङ्ग्, यत् स्वरेण पठ्यते तद् भवति सौण्ड् रीडिङ्ग् इति। अस्तु, परवर्ती प्रश्नं प्रति गच्छामः। किं वर्णस्य उच्चारणस्थानं न भवति, वर्णस्य उच्चारणस्थानं नास्ति एव, कण्ठः, तालु, दन्त्यः, पादः। प्रश्ने यदा आगतं तत् संस्कृतस्य उच्चारणसम्बन्धीय प्रश्नः अस्ति, अतः सामान्यरूपेण अन्येषामपि ज्ञातव्यं भवति एव। यथा किं वर्णस्य उच्चारणस्थानं नास्ति इत्युक्ते अस्माकं मुखात् एव वर्णस्य उच्चारणं भवति। एतेषु कः अंशः एव अस्माकं शरीरेण सह सम्बन्धितः नास्ति इत्युक्ते, मुखेन सह सम्बन्धितः नास्ति इत्युक्ते तद् भवति पादः इति। अतः अस्माकम् अत्र सम्यक् विकल्पः किं भवति, वर्णस्य उच्चारणस्थानं न भवति इत्युक्ते पादः एव भवति, अस्माकं वर्णस्य उच्चारणस्थानं न भवति एव। कण्ठे यदि पश्यामः चेत् अकुह विसर्जनीयानां कण्ठ इति भवति। दन्तः भवति चेत् तालु अनन्तरम् अस्ति, तालु भवति अस्माकम् इचु यशाणां तालु। कण्ठ किमस्ति, अकुह, अ इत्युक्ते अवर्ण, क इत्युक्ते क वर्गः, ह इत्युक्ते ह, अकुह पुनश्च विसर्ग, एतेषां सर्वेषां वर्णानाम् उच्चारणस्थानम् अस्ति कण्ठ इति। अनन्तरम् अस्ति तालु। तालु इति इदानीं किं भवति, इचु यशानां तालु, इ, च वर्ग, य वर्ग एवं तालव्यस्य, एतेषाम् उच्चारणस्थानं किं भवति, तालुतः भवति। दन्त इत्युक्ते किं भवति, लुतु लशानां दन्ता, लु, त इत्यादि वर्णानाम् उच्चारणस्थानं भवति दन्ततः इति। किञ्चित् लिखन्तु, अ, क वर्ग पुनश्च ह इतोपि विसर्ग, एतेषाम् उच्चारणस्थानं कण्ठः। तालु किं वदति, इ, च वर्ग, इचु य वर्ग एवं क्षम्यतां य एवं तालव्यस्य, एतेषाम् उच्चारणस्थानम् अस्ति तालु इति। दन्तमध्ये किं वदति, लुटु लशानां दन्ता इति, लु एवं त वर्ग, एतेषां वर्णानाम् उच्चारणस्थानम् अस्ति किं भवति, अस्माकं दन्तः अस्ति। परवर्ती प्रश्नं पश्यामः। आभ्यन्तरप्रयत्नः कतिविधः इति। अत्यन्तं महत्त्वपूर्णः प्रश्नः अस्ति, वास्तविकरूपेण भिन्नभिन्नस्थानेषु भिन्नं भिन्नं लिखितम् अस्ति। आभ्यन्तरप्रयत्नः कतिविधः इति, द्विविधः, त्रिविधः, चतुर्विधः अथवा पञ्चविधः वक्तुं शक्नुमः एव आभ्यन्तरप्रयत्नविषये। यतोहि एतत् किमस्ति, अस्माकं सिद्धान्तकौमुदीतः गृहीतम् अस्ति एव आभ्यन्तरप्रयत्नः कतिविधः इति। आभ्यन्तरप्रयत्नः यदि वयं पश्यामः चेत् अस्माकम् आभ्यन्तरप्रयत्नः किं भवति, वास्तविकरूपेण सिद्धान्तकौमुद्या अनुसारम् आभ्यन्तरप्रयत्नः अस्माकं भवति चतुर्विधः इति। अन्यस्थाने भिन्न पञ्चभागेषु व्यक्तं भवति। इत्युक्ते प्रयत्नशब्दस्य अर्थम् एकवारम् अवगच्छन्तु। प्रयत्नः इत्युक्ते उच्चारणस्य माध्यमः इति। प्रयत्नः वास्तविकरूपेण द्विविधं भवति, एकमस्ति आभ्यन्तरप्रयत्नः, अन्यमेकमस्ति बाह्यप्रयत्नः इति। आभ्यन्तरप्रयत्नः मुख्यरूपेण किम् अस्ति, स्पष्टः, ईषस्पष्टः, विवृतः, संवृतः इति। स्पष्ट इत्युक्ते के न, सर्वे वर्गीयव्यञ्जनाः स्पर्शवर्णाः एते सर्वे भवन्ति स्पष्टवर्णाः। ईषस्पष्ट के, ईषस्पष्ट भवन्ति अन्तस्थवर्णाः। पुनश्च अस्ति विवृतः। विवृतः कः वर्णः भवति, न, सर्वे ह्रस्वदीर्घप्लुतवर्णाः भवन्ति विवृतः वर्णाः। अनन्तरं वदति पुनश्च किम् अस्ति, न, संवृतवर्णः कः, संवृतवर्णः भवति ह्रस्व अकार भवति अस्माकं संवृतवर्णः इति। एवं प्रकारेण अस्माकं किं भवति, आभ्यन्तरप्रयत्नः चतुर्षु भागेषु विभक्तं भवति। कदाचित् यदि आगच्छति ईषद्विवृतवर्णः कः इत्युक्ते, ईषद्विवृतवर्णः भवति अस्माकम् उष्णवर्णः इति। किन्तु नैकेषु स्थानेषु चतुर्भागेषु इति लिखितमस्ति, केषुचित् स्थानेषु पञ्चभागम् इति लिखितं भवति एव। अतः उभयम् उत्तरं शुद्धम् इति वयं वक्तुं शक्नुमः। उभयं तेषु एकं यदि शुद्धं भवति तद् भवति चतुर्भागेषु इति, तद् तेन सह एव चिन्तयतु एव सर्वदा। तथैव यदि बाह्यप्रयत्नविषये पश्यामः चेत् बाह्यप्रयत्नः वास्तविकरूपेण किं भवति, एकादश भागेषु व्यक्तं भवति। एकदं भवति विवार श्वास अघोषः, संवार नाद घोषः, अल्पप्राण महाप्राण, तथैव ये अस्माकं ते इति सन्ति, यथा उदात अनुदात स्वरित इति। अतः अत्र तद्विषये न चर्चां कुर्मः, यतोहि बाह्यप्रयत्नविषये तु तथा प्रश्नः अपि न आगच्छति। स्वरभेदात् त्रयः, उदात अनुदात अपरेकः किम् अस्ति इत्युक्ते स्वरभेदात् त्रयः सन्ति, उदार अनुदात, परवर्ती समये आगच्छति स्वरितः इति। एवं प्रकारेण अत्र किं भवति, सम्यक् विकल्पः भवति स्वरितः इति। तर्हि मित्राणि, अत्र अस्ति व्याकरणसम्पर्के केचन प्रश्नाः सन्ति, तानपि चर्चां कर्तुं शक्नुमः। शुद्धवाक्यं चिनोतु,
माता पूज्याः मातरः पूज्या माता पूज्या मातरः पूज्यः। पश्यामः चेत् तत्र सम्यक् विकल्पः किम् अस्ति, शुद्धं वाक्यम् अत्र किम् अस्ति, माता पूज्या इति। यतो प्रथमवाक्ये एतत् पूज्य इति बहुवचने अस्ति, अतः एतद् अशुद्धम् अस्ति। द्वितीयवाक्ये मातरः इति बहुवचने अस्ति, अतः एतदपि अशुद्धम् अस्ति। तृतीयवाक्ये मातरः इति तु अस्ति, किन्तु पूज्यः इति पुल्लिङ्गे अस्ति, अतः एतदपि अशुद्धं भवति। अतः सम्यक् किम् अस्ति, माता पूज्या इति शुद्धमेव भवति एव। परवर्ती प्रश्नः अस्ति, शुद्धं पदं चिनोतु। शुद्धं पदं चिनोतु। अपराह्नः यत्र नकारम् अस्ति, परवर्ती अस्ति अपराह्नः, यत्र न अस्ति अपराह्नं, पुनश्च अपराह्नानि। पश्यामः चेत् अत्र सम्यक् विकल्पः किम् अस्ति, अत्र सम्यक् विकल्पः भवति अपराह्नः इति यत्र णकारः अस्ति तदेव शुद्धम् उत्तरम् अस्माकं भवति एव। परवर्ती प्रश्नं पश्यामः, किम् अशुद्धं पदम्। एतेषु अशुद्धं पदं किम् अस्ति इति वदति। धूलिसात्, अग्निसात्, आत्मसात्, भस्मसात्। भवन्तः वक्तुम् अर्हन्ति अशुद्धं पदम् अत्र किम् इत्युक्ते भस्मसात् इति अत्र अशुद्धं भवति। परवर्ती प्रश्नः अस्ति, दुष्टः शिष्टं कुध्यति। रेखाङ्कितपदस्थाने शुद्धं पदं चिनुत। दुष्टं शिष्टं कुध्यति, अत्र रेखाङ्कितपदे शुद्धं पदं किं भवति। शिष्टेन, शिष्टेण, शिष्टाय, शिष्टात्। दुष्टः शिष्टाय कुध्यति, अत्र दुष्टः शिष्टाय कुध्यति। क्रुद्धु धातुयोगे चतुर्थी इति नियमः तत्र वर्तते एव, अधिकं चर्चां न कुर्मः एव। पितृशब्दस्य द्वितीय बहुवचनरूपं किं भवति। पितृशब्दस्य द्वितीय बहुवचनरूपम् इत्युक्ते पितॄन् इति शब्दः भवति। पिता, पितरौ, पितरः इति भवति। अनन्तरम् अस्ति पितॄन् इति शब्दं भवति, द्वितीय बहुवचनं शुद्धं भवति एव पितॄन् इति। परवर्ती शब्दः अस्ति, तिङन्तपदं किं। कुत्र तिङ् इति अन्तिमं पदं भवति। क्रियापदं, कृदन्तपदं, समस्तपदं, तद्धितपदं। पश्यामः चेत् तत्र सम्यक् विकल्पः किं भवति, कुत्र कुत्र तिङ् इति पदं निष्पन्नम् आगच्छति चेत् तद्भवति क्रियापदं। यथा पठन्ति, पठति इत्यत्र तिङ् इति आगच्छति, तिप्तस्जि इति आगच्छति, अतः तिङन्तपदं किम् इत्युक्ते क्रियापदं भवति एव। परवर्ती प्रश्नः अस्ति, कः घञ्प्रत्ययान्तशब्दः। घञ्प्रत्ययान्तशब्दः एतेषु कः। मुक्तिः, पठनं, गत्वा, रोगः। पश्यामः चेत् तत्र किं सम्यक् विकल्पः भवति। मुक्तिः अत्र किं भवति, मुच् युक्त तिन्, तिन् प्रत्ययस्य आगमनं भवति। प्रथमविकल्पे तिन् इति प्रत्ययस्य आगमनं भवति, अतः एतद् अशुद्धं भवति। द्वितीयविकल्पे पठनम् इति यदि पश्यामः चेत् पठनं मध्ये ल्यूट् इति प्रत्ययस्य आगमनम् अस्ति। तृतीयविकल्पे त्वा इति विकल्पस्य आगमनं भवति, अतः त्रिषु स्थानेषु प्रत्ययः अस्ति। एकस्मिन् स्थाने तिन्, त्वा, पुनश्च ल्यूट् अस्ति, अतः रूज् युक्त घञ् रोगः इति पदस्य निष्पन्नं भवति एव, अतः सम्यक् विकल्पः अत्र रोगः इति भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। क्षणमेकं। पतन् इत्यत्र प्रत्ययः किम् अस्ति। पत्युक्त ल्यूट्, पत्युक्त तबतु, पत्युक्त शत्रु, पत्युक्त तिन्। अत्र किं सम्यक् उत्तरम् अस्ति इत्युक्ते पत्युक्त शत्रु पतन् इति शब्दं भवति। यथा प्रारम्भिकसमये पतत् इति आगच्छति, अनन्तरं पतत् अनन्तरमेव किं भवति, क्षणमेकं, पतत् इति शत्रुप्रत्ययान्ते आगच्छति, अनन्तरं तत्र नपुंसकलिङ्गे भवति, पतत् परं भवति पुल्लिङ्गे पतन्, नपुंसकलिङ्गे पतन्ति, क्षम्यतां, पतन्ति इति रूपमेव भवति एव। पतयुक्त तबतु मध्ये पतितवान् अथवा पतितवती भवति, पतियुक्त ल्यूट् मध्ये पतनम् इति भवति एव। अस्तु, परवर्ती प्रश्नं गच्छामः। अग्नित्यस्य स्त्रीप्रत्ययरूपम्, अग्नित्यस्य स्त्रीप्रत्ययरूपम् अग्नायि इति स्मरणे स्थापनीयः भवति। अग्नि, अग्नायि इति आगच्छति एव। अस्तु, इतोपि व्याकरणसम्पर्के कश्चन प्रश्नः भवति, अव्ययभाव समाससन्दर्भात् एव अस्ति। यथा सुखं सुखम् अनतिक्रम्य, यथा सुखं सुखम् अनतिक्रम्य इति भवति एव। अनन्तरम् अस्ति शान्तं, शान्तम् इत्यत्र कः किमस्ति, अत्र प्रत्ययः अस्ति संयुक्त तिम्, संयुक्त त्वा, संयुक्त त अथवा संयुक्त तबतु। अत्र सम्यक् विकल्पः किं भवति, शान्तः इत्यत्र संयुक्त त शान्तः इति भवति। संयुक्त तिन् भवति चेत् शान्ति इति भवति। तबतु प्रत्यये तु भिन्नप्रसङ्गः अस्ति, किन्तु अत्र सम्यक् विकल्पः किं भवति, संयुक्त त शान्तम् इति पदं निष्पन्नं भवति एव। अस्तु, अग्रे अस्ति, क्षणमेकं, व्याकरणसम्पर्कीय प्रश्नः भवति। मत्वा, अत्र किं भवति, धातु पुनश्च प्रत्ययः किम् अस्ति। मन्युक्तत्वा मत्वा इति भवति। मन्युक्तत्वा मत्वा इति भवति। मन्युक्तता मतः इति आगच्छति, अत्र मन्युक्तता मतः, मन्युक्ततिन् मतिः, मन्युक्ततवतु तु भिन्नप्रसङ्गः अस्ति, तत्तु मम ध्याने नास्ति, किन्तु अत्र मज्युक्तत्वा मन्युक्तत्वा मत्वा इति भवति। अत्र त प्रत्यये मतः, तिन् प्रत्यये मतिः इति भवति।
अस्तु मित्राणि, एते एव अद्यतन केचन प्रश्नाः आसन्। अद्य तु अपि समयः भवति, पुनश्च आगामि सत्रे इतोपि कांश्चन प्रश्नः इत्युक्ते 2019 तम वर्षस्य ये प्रश्नाः आसन् तान् प्रश्नान् एव अग्रिमसत्रे पुनश्च वयं चर्चां कुर्मः। तावत्पर्यन्तं भवन्तः सुखिनः भवन्तु, परीक्षार्थं सिद्धतां कुर्वन्तु। विरमामि। जयतु भारतं, वदतु संस्कृतं। धन्यवादः, शुभरात्रिः।